हरिः ओम् श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं पञ्चाशत्तमं दशकम्। अस्सासुरवधवर्णनं बकासुरवधवर्णनं च। तरलमृदु मृदुवृन्दे मृदवृन्दे वृन्दावने दमनोहरे पशुपशुभिः साकं वत्सानुपालन पालनलोलुपः हरधर सको देव श्रीमन् विचेरिदधारयन् धरळि मुरळी नेत्रं नेत्राभिरामतनुद्युतिः विहितगत विहित जगति रक्षल्लक्षी कराम्बुजलालितं ददितचरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभो सम्पूरितं तरुवल्लरी सलिलधरणी गोत्रक्षेत्रादिकं कमलापते वलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुना विपुलयमुनातीरे गोवर्धनाचलमुद्धसु ललितमुरलीनादं संसारयन् खलु वासकं कचन दिवसे दैचं वत्सावृतिं त्वमुदैक्षताः रभसवलसत्पुच्छौ इच्छायतोऽस्य लोकयन् किमपि वलितस्कन्दं प्रतीक्षमुदीक्षितं मदत चरणे बिभ्रद्विभ्रामयन् मुहुरुत्सकैः कुहचन महारुक्षे चिक्षेपितक्षत जीवितं पति निपतित महादैत्ये त्यात्या दुरात्मनि तत्क्षणम् निपतन जवक्षोणिरुहक्षतकानने पीति परिमेले द्वन्द्वावकाः सुकुमार कुसुमोत्करैः विसरसि भवतो वर्षन्ति नाम तदा हरे सुरसि सुरभिलतमां मुद्दस्कुतः सुकुमावडी विपेतति तवेत्यत्युक्तो बाले सहेलबुधैरयः चटितदनुजस्थेपेनोध्वं गतस्तरुमण्डलां कुसुमनिकरं सोऽयं नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे पुरुषातपे तपनतनया पादः पातुका पातु पातुङ्गता भवदाययः जटितगरुतं प्रेक्षामासुर्भकं खलु विस्मृतं स्मृतिधरं गरुच्छेदी कैलासशैलमिवापरम् सपति सलिलं गोपव्राते भवन्तमभिद्रुतः सकिल निगलन्निग्नप्रख्यं पुनर्धुतमुद्वमन् गलयितुमकान्तोक्षाः कोट्या तदा सुभवान् विभो खलजन विदा चुञ्चु चुञ्चु गृहय्य ददारतं सपदि सहजां सन्दृष्टं वामृतां खलु सूदनाम् अनुजमघमप्यग्रे कत्वा प्रतीक्षतमवामेव वा शमननिलयं याते तस्मिन् बके सुमनो गणे किरति सुमनो वृन्दौ वृन्दावनात् गृहमै यथाः ललितमुरलीनादं दुरान्विषम्य वधूजनैः त्वरितमुपगम्याराधारूढमोदमुदीक्षितः जननी जनितजननी नन्दानन्दः समीरणमन्दिर प्रतितसुते प्रतितसते सौरे दूरीकुरुश्रममामयान्
इति श्रीमन्नारायणे वत्सासुरवधवर्णनं बकासुरवर्धनं चेति बकासुरवधवर्णनं चेति पञ्चाशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ एकपञ्चाशत्तमं दशकम् अकासुरवधवर्णनम्। कदाचन व्रज शिशुभिः समं भवान् वनासने मिहितिमतिं प्रगेतराम् समावृतो बहुतर वत्समण्डलैः सते मनैः निरगमने मदीशजेमनैः निरत्यतस्तव कर्णाम्बुजद्वयात् नुदञ्चितं त्रिभुवनपावनं रजः महर्षयः पुलक धरैः कलेबरैः दरैः कलेबरैः उदूरिः धृतभवदीक्षणोत्सवाः प्रचारयच्च विरलसाध्वले तले पशून् विभो भवति समं कुमारकैः अघासुरोऽन्यरुणदघादवर्तनी भयानकः सपदे नयानकाकृति महाजल प्रतिमतनोर्गुहानि प्रसारे प्रदित मुखस्य कानने मुकोदरं दहरण कौतुकाद्भुताः काद्गदाः कुमारिका किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोपरं तदत्तनोपसुपकुले सवात्सके इदन्निदं त्वमपि विवेशत प्रभो सुहृद्जनौ विवरणमासुरक्षितुं गलोदरे विपुलतर वर्ष्मणा त्वया महोरगे लुठति निरुद्धमारुते द्रुतं भवान् विदलितकण्ठमण्डले मण्डलः विमोचयन् पशून् विनिर्ययौ चनन्ति विद्रुतपकमार्धमास्थितं महासुर प्रभव महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थले नृतुरथो जगुसुरा सविस्मयै कमलभवादिभिः सुरैः अनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषि स्वकैर्भवा भोजनोत्सवं विशानिकामपि मुरलिं नितम्बके निवेशयन् कबलधरं कराम्बुजे प्रहासयन् कलवचने कुमारकान् बुभोजित त्रिदिशा गणैर्मुदा नुतः सुखासनं द्विहतव गोपमण्डले मुखासनात् प्रियमिव देवमण्डले इति स्तुतैस्तैद सवरे जगत्पते मरुगदान् प्रपाहिमाम् इति श्रीमन्नारायणे अगासुरवर्णनं एकपञ्चाशत्तमं दशकं समाप्तं। नारायणाखिल गुरु भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। पञ्चाशत्तमं दशकं ब्रह्मकृतवत्सा आहारवर्णनम् अन्यावतारनिकरेकनि निरीक्षितं ते भूमातिरेकमभिवेक्ष तदाघमोक्षे ब्रह्मा परीक्षितुमना सपरोक्षभावं निन्नेदवस गणात् प्रवितत्यमायां वत्सा न वीक्ष विवशे पशुगोत्तरेतान् आनेतु काम इव धातुमतानुवर्ती संसामि भक्तकबलो गतवांस्तदानीं भुक्तास्तिरोदित सरोजवः भवः
कुमारान् वत्सायितस्तदनुगोपगणायितस्त्वं शिक्षादिपाण्डमुरली कमलादिरूपः प्राग्वद्विहत् स्तुत्य विपिनेषु चिराय सायुं त्वं माययाद बहुधा व्रजमाययाथा तामेव शक्य गवलादिमयं ददानः भूयस्त्वमेव पशुवत्स कर वत्सकबालरूपः गोरूपिणीभिरपि गोपवधूमयैभिः आसादितोऽसि जडली भरति प्रहर्षात् जीवं हि कञ्चिदभिमानवसात् वसात् स्वकीयं मत्सातनुज इति रागभरं वहन्त्यः आत्मानमेव तु भवन्तमवाप्य सूनं प्रीतं ययुर्न कियतीं वनिताश्च गावः एवं प्रतिक्षणविजृम्भितवर्षभारं भारनिश्चेष गोपगणलालितभूरिमूर्तिं त्वामग्रजोऽपि बबुधे किल वत्सरां ते ब्रह्मात्तनोरपि महायुवयोर्निशेषः वर्षावधो पुनः नवपुरातनवत्सपालान् दृष्टा विवेकं वसृणे दुहिने विमूढे प्रादिदृश प्रतिनवान् मकुटाङ्गदादि शम्भूषांश्च चतुर्भुजयुजः सजलाम्बुजाभान् प्रत्येकमेव कमला परिलालिताङ्गान् भोगीन्द्रभोगसेनान् नयनाभिरामान् नीलानिमीलितदृशः सकनादियोगी व्यासेविता कमलभूर्भुवतो ददर्शा नारायणाकृतिमसंख्य तमां निरीक्षा सर्वत्र सेवकिमिति समवेक्ष दाता मायानिमग्रहृदयो विमोह यावत् एको बभूविद तदा कमलार्धपाणिः नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वां तत्त्वा च नूनवति धातरि धातयाते ओतैः समं प्रतिमुतैः प्रविशन्निकेतं वातालयाद्विभो परिपाहि रोगात् इति श्रीमन्नारायणीये ब्रह्मकृतवत्सापहारवर्णनं नाम पंचाशत्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अति त्रिपञ्चाशत्तमं दशकं सूनकासुरवधवर्णनं धेनुकासुरवधवर्णनम् अतीतबाल्यं जगतां पते त्वम् उपेत्य बहुगण्डवयो मनोज्ञम् उपेक्षुत्सावनमुत्सवेन प्रावर्तता गो गणपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्वराधीश तव प्रवृत्तिः कोत्र परित्राण कृतेवती नः तदेव वदेव प्रबुद्धास्तदा यत् कदापि ब्रावीड समौवनन् वनान्ते मनस्श्रियौ वीक्ष चरन् सुखेन सीदामनाम्नः सकस्य वासः दामोदगा मोदादगाधेनुकद्काननं त्वम् उत्ताल नीलिमहे तदुक्त्या बालेन दूतेन बलेन दोर्भ्यां मृदु करश्चाभ्यतु व्यपतु तत्पुरस्तात् फलोत्करो धेनुकदानवोऽपि समुद्यतो धेनुकपालनेऽहं कदं वदं धेनुकमर्च्य पूर्वे
इतीव मत्वा मधु ध्रुवमग्रजेन सुरोघयोद्धारमजीघनस्त्वं तदीयभृत्यानपि बम्पुतत्वेनोपागता नग्रज संयुतस्त्वं जम्बूफलानीव तदादिरास्तः तालेषु केलन् भगवन् निरास्तः विनिघ्नति यद बाम्बु कौभ जम्बु कौभं सनामकत्वानुत्स्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिं प्रसिद्धं यतिरेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्वेति सुरैर्नुतस्त्वं सत्यं फलं जातमहेति आसी बाले समं फलान्यभुङ्क्ता मधुद्रवस्तुन्ति बृहन्ति तानि फलानि मेदो भरभृन्ति भुक्त्या तृप्तैश्च दृप्तैर्भवनं विफलो वाहद्विरागाः खलु बालकैस्त्वं हतो हतो धेनुकैश्चुपेत्या पालान्यदिर्बद्धिर्दद्भिर्मा धूराणि लोकैः जयेति जीवेति सुतो विभुत्वं मरुद्वराधीश्वर पाहि रोगात् इति श्रीमन्नारायणीये धेनुकासुरवधवर्णनन्नाम त्रिपञ्चाशत्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते चतुःपञ्चाशत्तमं दशकं कालीयस्य यमुनाहरणे निवासस्य कारणवर्णनं तस्यैवोत्कर्षो नाम पूर्वं कालिन्द्यतन्त्वां सप्ततपस्यन् मेनं व्राते स्नेहवान् भोगलोले ताज्यं साक्षाद्दैक्षत्रागे कदाचित् तद्वाहं तं चक्षुदं रुक्षशूनं मीनं कञ्चिच्चतल् रक्षयन् सः तप्तचित्ते सप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालीय क्वेलदर्पात् सर्वारान्ते कल्पितं भागमस्नन् तेन क्रोधात् तत्पदाम्भोजभाजा पक्षिक्षिप्त तद्दुप्रापं पयोगात् घोरे तस्मिन् जानीरवासे तीरावृक्षा वीक्ष्यतां क्षेलवेगात् पक्षिव्राताः प्रेतुरर्भे पतन्तः कारुण्यार्धं तन्मस्तेन जातं काले तस्मिन्नेकदा शिरपाणिं मुक्ता याते यामुनं काननान्तम् तयुद्धाम भीष्मोष्मतत्ताः गोपाला व्यापिपन् खेलतोऽयं नस्य जीवान् इच्युतान् क्ष्मातलेतान् विश्वान् पश्यन्नच्युतं चच्युतत्वं यथार्थं प्राप्योपान्तं जीवयामासि दित्राक् निपीयूषाम्भोवत्तिभिकटाक्षैः किं जातो वर्षातिरेकं सर्वाङ्गेष्वच्चित्स्थितः गोपसङ्गाः दुष्टाङ्ग्रे त्वां तत्कृतं तद्विदन्तः तामाङ्गालिङ्गन् दृष्टनाना प्रभावा गावच्चैवं जीवाः क्षणेन पीतानन्दास्त्वां च दृष्ट्वा पुरस्तात्
ग्रादावप्रुः सर्वतो वर्षबाष्पं व्यामुञ्चन्त्यो मन्दमन्द्यन्निदानादाः रोमाञ्चोऽयं सर्वतो नः शरीरे गुह्यस्यन्तं काचिनन्दादमूर्ध्या आश्चर्योऽयं प्रेक्षवेगो मुकुन्दे च्युक्तो गोपैर्नन्दितो नन्दितो भूः एवं भक्तान्मुक्तजीवानपि त्वं मूर्धापाङ्गैरस्तभो रस्तरोगां स्थनोषि तादृग्भू तादृग् तादृग्भूतस्फीतकारुण्यभूमा लोकात्माया वायुगेहादिवासा इति श्रीमन्नारायणीये का कालीयस्य यमुना हृदे निवासस्य कारणवर्णनं नाम चतुष्पञ्चाशत्तमं दशकं समाप्तं नारायण ओ भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते श्री पंचाशत्तमं दशकं कालीयवर्णनं कालीयम कालीयमर्धने कालीयनर्धनवर्णनम् अथवारिणघोरं पणिनर्तन पणिनन्नर्तन अधवारिण्यघोरं पणिनं प्रतिवारतियुं कृतधीर्भगवन् धृतमारितधीरगणीपतरुं विषमारुतशोषितपर्णचयम् अधिरूह्य पदाम्बुरुहेण च तं नवपल्लवतुल्यमनोज्ञरुचा हृदवारिणि दूरतरण्यपतः परिघूर्णतघोरतरङ्गगणे भुवनत्रयभारभृतो भवतः गुरुभारविकम्पि विजृम्भिजला परियति स्म धनुःशतकं तटनी झटिति स्फुटघोषवती अत दिक्षु विदिक्षु परीक्षुभिः रमितो वा धरवारिणिदादभरैः उदकादुदगादु रगाधिपतिः तदुपां तमसां तरुषां धमनाः फणिसुम्बसहस्रविनिस्सुमरज्ज्वलदन्निकणोग्रह विशाम्बुधरम् पुरतपनिनं समलोकयदा बहुशृङ्गिणमञ्जनशैलमिव जलदग्निपरीक्ष परीक्षरदुग्रविशशनोष्मस्भरं समहाभुजगः परिदश्य भवन्तबलं समवेष्टे यद् स्फुटचेष्टमहो अविलोक्य भवन्तमथाकुलिते तटकामिनि बालकधेनुगणे व्रजगेहतलेभ्य निमित्तशतं समुदीक्ष्य गता यमुना पशुपाः अखिलेषु विभो भवदीयदशाम् अवलोक्य जिहासुषु जीवभरं पणिबन्धनमाशु विमुच्य जवात् उदगम्यत सजुषा भवता अधिरूह्य ततः राजपणान् नृते भवता मृदुपादरुचा स्खलसिञ्चितनूपुरमञ्जुमिलत्करकङ्कणसङ्कुलसङ्क्वणितं जहुष पशुपात्स्तुषुर्मुनयः ववृषु कुसुमानि सुरेन्द्रगणा वयिञ्चति मारुतगेहपते परिपाहि समं तम दान्तददातु इति श्रीमन्नारायणीये पञ्चपञ्चाशत्तमं दशकं कालीयमर्दनवर्णनं
कालीयनर्तनवर्णनं नाम पञ्चपञ्चाशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अतः षट्पञ्चाशत्तमं दशकं कालीयमर्दने भवदनुग्रहवर्णनम्। रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्थदपन्नगे अमरताडितदुन्दुभि सुन्दरं वियति गायति दैवतयौवते। नमति तदं यद्यदमुष्यशिरो हरे परिविहाय तदुन्नतमुन्नतं परिमथन् पदपङ्करुहाचिरं यहरदा करतालमनोहरं तद तद तदवपन्नगविभुग्नपणागणे गलितशोषितपादसे पाणिपतावव सीदति सन्नताः तदबलास्तव माधवपाय पादयोः अयि पुरैव चिराय परिसृत तदनुभाव विलीनहृदोहिताः मुनिभिरप्यवनाप्य तत्पथैः सवैः नुनूरीशभवन्तमयन्त्रितं वनिवधूगण भक्तिविलोकन प्रविकसत्करुणाकुलचेतसा मणिपतिर्भवता च्युतजीवितः त्वयि समर्पितमूर्तिरवान् मत् मरणकंव्रजवारधिमध्यगं पनीरिपुन्न करोति विरोधिताम् इति भवद्वचनान्यतिमानयन् पणिपतिर्नर गादुरगै समं पणिववधूजन दत्तमणिव्रजत् जलित हारतुकूलविभूषितः तटगतैः प्रमदासुरविमिश्रितैः समगतः स्वजनैः वसावदौ निशि पुनस्तमसा व्रजमन्दिरं रजितुमक्षमयेव जनोत्करे नपति तत्र भवच्चराश्रये ववृक दवकृशानुरवृन्धसमन्ततः प्रबुदिता दधपालय पालये जुतदयदातरवान् पशुपालकान् अवितुमासु पदादमहानलं किमिह चित्रमयं खलु ते मुखम् शिखिनी वर्णत एव हि तथा परिलसत्यधुना क्रियमायाप्यसौ इति स्नुतः पशुपैर्मुदितैर्विभो हरे दुरितैः सह मे गदान् इति श्रीमन्नारायणीये कालीयमर्दने भवदनुग्रहवर्णनं नाम षट्पञ्चाशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो सप्तपञ्चाशत्तमं दशकं प्रलम्बासुरवधवर्णनं तामसकस्वापि दिने कामद भगवन् गतो भवान् विपिनं सुर सूनुभिरपि भोपानं धेनुभिरसंवृतो रसद्वेषः सन्दर्शन्बलाय सैरं वृन्दावनश्रियं विमलां काण्डीरैः सह बालैः भाण्डीरकमागमो पटन् क्रीडन् तावकनिधनस्पृहालु मूर्तिरदयालुः दैत्यपल् प्रलम्बनाम ब्रह्मबाहु भवन्तमापेदे जानन्नप्यनिजानन्निव
तेन समं निबद्ध सौहार्दः कटनिकटे पटनिकटे पटो पशुपौ व्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्ञतन्मन् सङ्घं बलभद्रकं भवत्कमपि तद्बलभीरुं दैत्यं तद्बलगतमन्वथा मन्यथा भगवन् कल्पितविजेत्रवाहन् वहने वसुरे समरे परमा परयूथकं सदयिततरं श्रीदामा नमदत्ताः पराजितो भक्तदासतां प्रदयन् एवं बहुषु विभूमन् बालेषु वहस्सु वाह्यमानेषु रामा विजितः प्रलम्बः जहारतं दूरतो भरद्भीत्या तद्दूरं गमयितं तं दृष्टा हलिनी विहितगरिमभरे दैत्यं स्वरूपमाकात् यद्रूपात् सहि बलोऽपि चकितो भूत् उत्सतया दैत्यतनः तन्मुखमालोक्य दूरतो रामः विगतभूयो दृढमिष्ट्वा मुष्ट्या वृषदुष्टसपदि पिष्टवानेनं हत्वा दानववीरं प्राप्तं बलमालिलिङ्गत प्रेम्णा तावनिर्मलतोर्युव्ययोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बनिधनमेव मारचयन् कालं विहाय सद्यः आलम्बरुचे हरि हरि क्लेशान् श्रीमन्नारायणे प्रलम्बासुरवधवर्णनं नाम सप्तपञ्चाशत्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते पञ्चाशत्तमं दशकं गोपानां दावाग्निमोक्षवर्णनं कहि विहरणलोले बालजाले प्रलम्ब प्रमथ न स विलम्बे देनव स्थैरचाराः कुतुकविनिविष्टा दूरदूरं चरन्त्यः कपि विपिनमेषि किमपि विपिनमहिषि काख्यमीशां बभूव अनधिगत निदाघा शौर्यवृन्दावनन्तात् बहिरिद्रमुपाय वयाताः काननन्द्येन दीनवस्ताः तव न विनिषिन्ना ऊष्मलग्रीष्मताप प्रसर विसरदम्बस्याकुला सम्भवापुः तदनु सहसहाये दूरनिश्यं मन्निश्वसौरे गलितसरणिमञ्जारण्यसञ्जातकेदं पशुकुलमभिवीक्ष्य क्षिप्रमातेनुपारात् नये गतवतीः सर्वतो गृह्यशृम्भे सकलहरति दीप्ते घोरभङ्कारभीमे शिखिने गीतमार्गा अद्ददग्धा इवार्ताः अहह भवनविन्दो पाहि पाहीति सर्वे शरणमुपगतस्त्वां तापः हस्तहरमेकम् अलमलमतिभीत्या सर्वतो मे नयध्वं दशमि
तव वाचा मीलिता से शेषु तेषु क्वनु दव दहनोऽसौ कुत्र मञ्जाटवीसा सपदि प्रवृत्ति क्रियेते हन्त काण्डीरदेशे भाण्डीरदेशे जय जय तव माया केयमीशेति शेषां नुतिभिरुदितासो बद्धनाना विलासः पुनरपि पिननां विपि पुनरपि विपिनां ते प्राचरः पाटलादि प्रसव निकरमात्रां ग्राह्यं घर्मानुभावे त्वविमुख विमोच्यै स्थापभारं वहन्तं तव भजन वदन्तं पङ्कमुच्चोषयन्तं तव पूज्य वधूपदञ्च दूरिते च प्रवाहं तपनमयम नैषि यामुनेषु स्थलेषु तदनु जलदजाले त्वद्वपुस्तुल्यभाभिः एकसदमादिविद्युत्पीतवासो विलासैः सकलभुवनभाजां हर्षदां हर्षवेलां चितिदरकुहरेषु सैरवापि व्यनैषीः कुहरदलनिविष्टं त्वा गरिष्ठं गिरीन्द्रः निखि शिखिकुलना नवकेका काकुभिस्तोत्रकारी स्फुटकटजकदम्भ सोमपुष्पाञ्जलिं च प्रविदधनुजा भेजे देवगोवर्धनोऽसौ अधशरदमुपेतां तां भवद्भक्तचेतः विमलसलिलपूरां मानयन् काननेषु तृणममलवनां ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम् इति श्रीमन्नारायणीये गोपानां देवाग्निमोक्षवर्णनं नाम अष्टपञ्चाशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते एकोनषष्टितमं दशकं वेणुगानवर्णनं तद्वपुर्नकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्षसम्मुहुरन्वहं प्रियः मन्मथोऽन्यधित मानसाक्रमात् तद्दिलोकनरतास्ततस्तता तत्ततः गोपिकास्तव शेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयः तद्गतेन मनसा मृगेक्षणा वेणुनादमुपकन्य दूरतः तद्विलास कथयाभिरेमिरे काननन्तमितवान् भवानपि सिग्धपादपतले मनोरमे व्यत्यया कलितपादमस्थिताः प्रत्यपूरयित वेणुनादिकां मारबाणकेचरीकुलं निर्विकारपशुपक्षिमण्डलं रावणं च दृषधामपि प्रभो तावकौ व्रजनि कूजितं वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्चलितपादपल्लवं तत्थितं तव परोक्षमप्यहो संविचिन्त्य मुहुर्व्रजनां दर्शिनीं केचरीं खगमृगान् पशूनपि तत्पदप्रणयकाननं च ताः धन्यमतिमन्वमानयन् आपिभेयं
मधरामृतं कदा वेणुमुग्धरसशेषमेकदा दूरतो बतपुतं दुराशये व्याकुला बहु इमा समामोहन् व्यच्चहं च पुनरित्तमङ्गनाः चित्तयोनि च नितादनुग्रहातु बद्धरागविवशास्त्वयि प्रभो तयुमा पुरिहा पुरिह कृत्यमूढतां रागस्तावज्जायते स्वभावात् मोक्षपायो यत्नस्यान्य स्यान्यवा स्यात् तासां चेकं तद्वयं बल्लब्धमासीत् भाग्यं पाहि मां मारुतेशा इति श्रीमन्नारायणीये एकोनषष्टितमं दशकं श्रीमन्नारायणीये वेणुगानवर्णनं नाम एकोनषष्टितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अधा षष्टितमं दशकं गोपीवस्त्रापहरणवर्णनम् मदनातुरचेतसोन्वहं भवदङ्घ्रि द्वयदास्य काम्यया तस्य काम्यया यमुना तटसिंहिसैकतीं तरलाक्षो गिरिजां समार्चिचन् तव नाम कथारता समं तथा समं सुदृशं सुदृशः पात्रपारुगता दतीम् उपहार सतैरा पूजयन् दयतो नन्दसुतो भवेदिति इति मासमुपाहितव्रताः तरलाक्षी लाक्षिविवीक्षिता भवान् करुणामृदुलो नदीतटं समयासीतनुगृहच्छेच्छया नियमावसितौ निजाम्बरं तटसीमन्यमवच्छदास्तदा यमुना जलकेलनाकुलाः तरतस्त्वामवलोक्य लज्जिताः कृपया नमिता नास्वतः वनिता संभरजालमन्तिके गीतं परिगृह्य भूरुः विपटन् त्वं तरसाधिरूढवान् दुपेत्य नियतां वसनं सुदृष्टो यथा तदम् इति नर्ममृदुस्मिते त्वयि ब्रुवति व्यामोहेवतु जनैः अयि जीवचिरं किशोरनः तव दासीरवरक्षसि कटोषितं प्रतिसाम्बरमम्बुजे क्षणे चुजितस्त्वं चितमेव दत्तवान् अधिरुह्य तटं कृताञ्जलिं पशुशुद्धं सगतिमीक्षतां वनवान्यखिलान्यनुग्रहं पुनरेवं गिरिमप्यदा मुदा विदितं ननु मनीषितं विदितारस्तिह योग्यमुत्तरं यमुना पुलिने सचन्द्रिकाः क्षणदायित्य बलास्त्वमूचिवान् उपकन्या भवं मुखच्युतं मधुनिष्यन्दिवचो मृगीदृशं प्रणयाय वीक्षते वदनाब्जं सुनकैर्गृहं गताः इति नन्ननुगृह्य पल्लवी विपिनां तेषु पुरेव सञ्चरन् करुणाशिशिरो हरे हर त्वरयामे सकलामयावलिम्
इति श्रीमन्नारायणीये गोपीवस्त्रापहरणवर्णनन्नामा षष्टितमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ एकषष्टितमं दशकं यज्जपश्चुद्धरणवर्णनम् तपश्च वृन्दावनतुति दूरतः वदङ्कतस्त्वं खलु खलु गोपगोकुलैः पुरदन्तरे भक्ततरद्विजाङ्गनाः कदम्बकानुग्रह ग्रहणान् ग्रहणाग्रहं वहन् ततो निरीक्षासरणे वनान्तरे किशोरलोकं क्षुदितं वृषाकुलम् अदूरतो यज्ञपरान् द्विजान् प्रति व्यसज्जयो दिवि याचनायतान् कतेष्वतो तेष्वपि जायते विदां कुमारकेशोदनया शुचिप्रभो सुश्रुतिस्थिरा अप्यभिनुन्योश्रुतिं न किञ्च दूदस्तुचुश्च महीसुरोत्तमा अनादरात् भिन्नधियो हि पालकाः समाय युर्युक्त मिदं हि यज्वशु चिरादभक्ता खलु ते महीसुरा कदुं हि भक्तं दयितैः समर्प्यते निवेदयत्वं जनाय मां दिशेयुरन्नं करुणाकुलायिमाः इति स्मिताद्धं भवते रितागताः ते धारकादारजनं ययाचिरे धनय्ययाचिरे गृहीतनाम्नि त्वयि सम्भ्रमाकुलाः चतुर्विधं भोज्य रसं प्रगृह्यतां चिरं त्वत्प्रविलोकनाग्रहा सखैर्निरुद्धा अपि चूर्णमाययोः विलोकपिञ्चं चिकुरे कपोलयोः समुल्लतत्कुण्डलमात्र मात्रपूर्मीक्षिते निधाय बाहु सुहृदं शशीमणि स्थितं भवन्तं समलोकयन्तताः तदा च काचिद्वदुपागमोद्यता गृहीतहस्तादयितेन यज्वना तदेव सन्त्यञ्च भवन्तमञ्जसा विवेशैवल्यमहो कृतिन्यसौ आदाय बोध्यान् गृह्यतां पुनः तदङ्गसङ्गस्पृहयोच्यति गृहम् विलोक्य यज्ञाय विसर्जयन्निमाः चकर्दबतॄनपि तास्वघर्षणान् निरूप्य दोषं निजमङ्गना जने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्ध्वतत्त्वैस्तमेभिक्षुतो द्विजैः स मरुत्वरादी स निरुन्दिमे गदान् इति श्रीमन्नारायणे यज्ञतत्तुद्धरणवर्णनन्नाम एकषष्टितमं दशकं समाप्तं। नारायणं किल गुरो भगवन्नमस्ते। नारायणं किल गुरो भगवन्नमस्ते। तदा विशिष्टतमं दशकम् इन्द्रयागविकातवर्णनं कदाचित् गोपालन् विहितमुखसंभारविभवान् विनिर्यक्षत्वं सौरे मघवमुदमुध्वंसितुमनाः जनानप्येतान् विनयमृदु नन्दादिपशुपान् अपृच्छको वायन् जनकज भवतामुद्यम इति मभाषे नन्दस्त्वां तननुविधेयो मघवतः मखो वर्षे वर्षे शुकयति वर्षेण पृथिवीं ऋणां वर्षाय तन्निखिलम्
मुपजीव जीव्यं महितले विशेषादस्माकं तु न सलिलजीवा हि बसवः अतिश्रुता वाचं पितुरयि भवनाः सरसं दिगेन् दिगे दिगेन् दिगे तन्नोत्सत्यं घनवचस्मिता सृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां न महारण्ये वृक्षा हिमवपरिमिन्द्राय ददते इदं तावत् सच्चै यदि यदि हसो न कुलधनम तदा जीव्या व्यासौ बली रचलभत्ते समुचितः सुरोभ्यो प्युत्कृष्टाननुधरणि देवाक्षितितले ततस्तेऽप्याराध्या इति जगदितत्वं जिगतत्वं निज जनान् बद्वाच श्रुत्वा बहुमते युतास्तेऽपि पशुपा जिजेन्द्रा नच्चन्तो बलिम ददुरुच्छैक्षितिधृते सुपुरुषमन मन्नादरयिताः तदा तमादशैलात्मा बलिमखिलं माभीरपुरतः अवोचच्चैवं तान् किमिह विदितं मे निगदितं गिरीन्द्रो नन्वेष सबलिबं सलमुपं भुङ्क्ते वपु स्ववपुषा अयं गोत्रो गोत्रस्वपि च कृपते कुपिते रक्षितमलं समस्तानिच्युक्ता जहुषुरखिला गोकुलजुषः परिप्रीता याता कलुबौधुपेता व्रजजुषः व्रजं यावत् तावन्निजमखि विभङ्गं निशमयन् भवन्तं जानन्नप्यधिज करजसा क्रान्तहृदयः रसेहे देवन्द्रस्त्वदुपरचितातोत्मन् तातोन्नतिरपि अनुष्यन् त्वं यातो मधुभिदपि देवेष्वविनयं विदत्ते चेन्नष्ट सदसां कोऽपि महिमा अतश्च शिष्ये वसुपहतकस्य श्रियमिति प्रवुत्तस्तां जेतुं सकिलमघवा दुरितनिधं निधिः तदा तदा वासं हन्तुं प्रलयजलदानम्बरभुवि प्रहिन्वन् विभ्राणः कलिशमयमभ्रेकगमनं गमनः प्रतस्ते नैर्यन्तर्दहनमधुरा जै वाहितः वहसितः भवन्मायो नैव वृति नवपते मोहनैतिकं सुरेन्द्रश्रुतेक्षेत् शुद्धक्षेत् द्विजकरुणया शैलकृपया जनासङ्कोस्माकं नियतयति विश्वासपशुपान् अहो किन्न यातो गिरिभिद्दिति सञ्चित्य निवसन् मरुभेदाधीश प्रणवम मुरवैरिन्मम गदान् इति श्रीमन्नारायणीये इन्द्रिया विघातवर्णनं नाम षष्टितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते गोवर्ध अथ त्रिषष्टितमं दशकं गोवर्धनोद्धरणवर्णनं ददृशिरे किल तत्क्षणमक्षतस्तनितकुं झुम्बितकम्पितदित्कटा
सुषमया भवदङ्गतुलागताः रजपदो परिवारिधरास्त्वया विपुलकरमे कमि विपुलकरकमिशैस्त्रो यथा धरानिपातैः दिशि दिशि पशुपानां मण्डले मन्यमाने कुपित हरिकृतान्नं कृतान्नः पाहि पाहीति तेषां वचनमजित न शृण्वन्मा भीतितेत्यबाणे कुलह्यः खलु गोत्रो दैवतं गोत्रशत्रोः मितिहंसद्यात् को न वः संशयोऽस्मिन् इति सहसित वादे देवगोवर्धनात्रिं त्वरितमुदमुमूलो मूलतो बालदोर्भ्यां तदनु गिरिवरस्य रुद्रस्य तावत् सिकितिलमृदुदेशे दूरतो वारितापे परिकर परिविस्रान् धेनुकोपानदस्तात् उपनिदददत्था सत्यपद्मेन शैलं भवति विधृतशैले बालिकापि वियस्यैः अपि विहति विलासं केलिपालादिलोले कोलिलापादिलोले सविधमिलितधेनोरेकहस्तेन कण्डु यति सति स्तोषमैषन्त सर्वे अतिमहान् गिरिरेषतु मामके करसरो अतिमहान् गिरिशेषतु नामके करसरो रुहितं धरते चिरं किमिदमद्भुतमत्रि बलं मिति तद्वलोकिभिराकदिपगोपकैः अहदात् जममस्यर्पवटोर्गिरं व्यदितबाहुरसाववरोषयेत् अतिहरि त्वयि बद्धविगर्हणः दिवस सप्तकमो मुग्रमवर्षयेत् अचलति त्वयि तेव पदं गदित सर्वजले च घनोत्करे अपहृते मरुतां पतिः तदपि तं संकितधी समुपाद्रवत् समुपेयुषि वर्षद्भरे तदा पशुपदे कुले च विनिर्गते भुवि विभो समुपाहित भूधरः समुदितैः पशुपैः परिरेभिषे धरणिमेव पुरा धृतमानसि क्षितिधरो धरणि तव श्रमः इति नुतस्विदशैः कमलापते गुरुपदालय पालय मां गदात् इति श्रीमन्नारायणीये गोवर्धनोद्धरणवर्णनं नाम 63तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अदा 63तमं दशकं गोविन्दाभिषेकवर्णनम्। अलोक्यशैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं तामभिमच्च विश्वे नग्नं भवज्ञातकमन्वपृच्छन् गर्गोदितो निर्गदितो जनाय निजाय वर्गाय तेन तातेन तव प्रभावः पूर्वाधिकस्त्वं यनुरागशेषाम् येषां ऐदिष्ट तावत् बहुमानभारः ततो मानोदित तत्त्वबोधः सुरादिराज्यस्य दिव्यगव्या उपेत्य तुष्टावस नष्टगर्वः सृष्ट्वा पदाब्जं मणिमौलिनाथे स्नेहस्फुटैस्तां सुरभिपयोभिः गोविन्दनामाङ्कितमभ्यषिञ्चत् ऐरावतो
पावृत दिव्य गंगा पादोभिरिन्द्रोऽपि इन्द्रोऽपि च जातवर्षः जगत्त्रयेशे त्वयि गोकुलेशे तदा शिक्ते सति गोपवाटः न नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेदे परतः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते मुनं प्रभाते न्यायस्पिता वारुण पूरुषेण नीतिस्तमाने तु मखः पुरीत्वं तां वारुणीं कः अङ्कारुणमध्यरूपा ससम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगुह्यतां तं तातम् उपागतस्तत्क्षणमात्मगेहं पिता वदत्तच्चरितं निजेभ्यः हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोक नबद्धतृष्णान् निरीक्ष विष्णो परमं पदं तत्परमं पदं तत् उपारमुन्यैस्तव स्वमदीदृशस्तान् स्फुरत्परानन्द भवत्प्रभाव प्रपूर्णकैवल्यमहापयोधौ पयोधौ चिरो निमग्नाः खलु कोपगङ्गाः स्वसैव भूमन् पुनरुद्धृतास्ते कद कर करबरद करबधर करब कर करबदवरदेवं देवपुत्रावतारे निजपदम मनवाभ्यं दर्शतं भक्तिभाजां दितिहपसु परूपी त्वं हि साक्षात् परात्मा पुनरिवासन् पाहि मामयेभ्यः इति गोविन्दाभिषेकवर्णनं नाम चतुष्षष्टितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते पंचषष्टितमं दशकं गोपी समागमनवर्णनं गोपी जनायकतितन्यमावसाने मारुत्सवं वदत त्वमथ साधयितुं प्रवृत्तः सान्द्रेण चान्द्रमसा श्रीकृताशेषु प्रापुरयो मुरलिकां यमुनावनान्ते समूर्जना अभिरुदितस्वरमण्डलाभिः समुच्चयन्तमखिलं भुवनान्तरालं तद्वेणुनादमुपकर्ण्य विभोतरुण्यः तत्तावदृशं कमपि चित्तमु विमोहमापुः तागे कृत्यनिरताः तनयप्रसक्ताः कान्तोपवेशेव नपराश्च सरोरुहाक्षः सर्वं विसृज्य मुरली रवमोहितास्ते कान्तारदेशमयकान्ततनो समेताः कच्चिन्निजाङ्गपरिभूषणमाददानाः वेणुप्रनादमुपकर्ण्य कृतार्थभूषाः त्वामा गता ननु तदैव विभूषिताभ्यम् तभ्यः तायेष रुचिरे धवलोचनाय हारं नितम्बभुवि काञ्चन धारयन्ति काञ्चीं च कण्ठभुविदेव समागता त्वाम् हारिद्वमात्मघनज जगनन्यमुकुन्दतुभ्यं यक्तं बभाष विवमे इव मुग्धं हि विशेषात् काचित् कुचे पुनरसज्जितकञ्चुलीका व्यामोहतौ
परवधू विरलक्ष्यमाणा त्वामाययो निरुप न प्रणयाति बारा राजाभिषेक विधये कलिसीधरे कलिसीधरे वा काश्चित् गृहात् किल निरेतुमपारयन्त्याः त्वामेव देव हृदयेषु सुदृढं विभाव्या दृढं विभाव्या देहं विधूय परिचित्सुखरूपमेकं त्वामाविशन् परमि मिमाननुधन्य धन्या जात्मना न परमात्मा तया स्मरन्त्यः नाद्यो गता परमा सगतिर्निना तं त्वां परकाश परमात्मतनुं कदञ्चित् चित्ते वहन्नमृतमश्रममश्नुनीया दरीभिः मुग्धिस्मिता वदन प्रण करुणावलोकी असीमकान्ति जलधिस्त्वमवेक्षमाणः विश्वैकवृत्य हरमे पवनेश रोगान् इति श्रीमन् इति गोपी समागमन इति गोपी समागमन वर्णन नाम पंचषष्टितमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ षष्ठषष्टितमं दशकं गोपीलादनवर्णनं गोपीजनाह्लादनवर्णनम् उपयतानां सदृशां कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरपिता जगाद वाममिव गगनगतं मुनिवहं श्रवणायुतं जगदकुलवधू धर्मं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् अकर्णते प्रतीपां वाणीमेनीदृशः परन्दीनाः मा करुणा सिन्धु परित्यजेत्यचिति चिरं विपुले स्ताः तासां विदितैर्लपितैः करुणाकुलमानसो मुरारे त्वम् अभिस्समं प्रवृत्तः यमुनापुलिनेषु कामबभिरन्तुं चन्द्रकरस्यन्दनसत् सुन्दर यमुना तटान्तवीथीषु गोपी जनोत्तरीयैः आपादित संस्तरोऽन्यशीतस्त्वं सुमधुर नर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः काण्डालिङ्गनसङ्गैः तमङ्गनालोकमाकुली च वृषे वासो हरणदिनीय यद्वासो हरण प्रतिश्रुतं तासां तदपि विभोरसविवशस् शान्तानां कान्तबभ्रुवामदधाः कन्दलितघर्मलेशं कुन्दमृदुस्मेरकवक्तपादोजं नन्दसुतत्वं त्रिजगत् सुन्दरयमुनां गुह्य नन्दिता बालाः विरहे शृङ्गारमयश्च सङ्गमे हि त्वं निरतामङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदं राडुतुङ्गपयोधरा साधुपरीरं बलोलभात्मानं लोलुप आधारे भवन्तं भुवनपुरादेशमयेष सकलगदान् इति श्रीमन्नारायणीये गोपीलादनवर्णनं नाम षष्टितमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते सप्तषष्टितमं दशकं
तिरोधानादिव दानादिवर्णनम् स्फुरस्वरानन्द रसात्मकेन चया समादितभोगलीला आसीममानन्दभरं प्रपन्नाः महान्तमापुर्नदमम्बुजाक्षः निलीयते सौमयि मय्यमायं रमापतिर्निष्वमनोभिरामः इति स्म सर्वा कलिताभिः मानाः ईक्षगोविन्दतिरोहितो भूः राधाभिधं तावद जातवर्वाः अतिप्रिया गोपवधूमुरारे वधूमुरारे भवानुपादाय गतो विदूरं तया सहस्रैरविकारहारे तिरोहिते तत्त्वजातपादाः समं समेता कमलायताक्षः वनेरने त्वं परिमार्गयन्त्यः विषादमापुर्भगवन्नपारम् आचूतः चम्पककर्णिकार आमल्लिके मालति बालवर्यः किं वीक्षतोऽनुहृदयैकचोरः इच्छादितावत् प्रवण्णाविलेपुः निरीक्षतोऽयं सखी पंकजाक्षः पुरो समेत्याकुलमालपन्ति त्वां भावना चक्षुषि वीक्षकाचित् तं सखीनां द्विगुणी चकारा तदात्मिकास्ता यमुना तटान्ते तवानुकुचु तवानुचक्षु विरचेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया विमुक्तां ददृशश्च दातां ततः समन्ता विपिने समन्तात् तमोवतारावधि मार्गयन्त्यः पुनर्विमिश्रा यमुना तटां ते वृषौ विलेपुश्च जगुर्गुणांस्ते तदा व्यदा संकुलमानसानां वज्राङ्गनानां करुणैकसिन्धो जगत्री मोहनात्मा सम्पादुरासि रयि मन्दहासि संविद्ध संदर्शनमात्मकान्तं त्वं वीक्षत तन्व्यं सहसा तदानीं किङ्किन चक्षुप्रमिदाति भारात् सत्त्वं ददात् पालय मारुतेशा इति श्रीमन्नारायणीये भगवस्तिरोधादादिवर्णनं नाम सप्तषष्टितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते इति अष्टषष्टितमं दशकम् गोपीनां भगवत्समागमादिवर्णनं तव विलोकना गोपिका जनाः प्रमदसङ्कुला पङ्कजेक्षणा अमृतधारया सम्प्लुता इव स्तिमितं तत्पुरोगताः तदनु काचना तत्कराम्बुजं सपदि गृह्णति निर्विसङ्कितं कनपयोदरे सन्निधाय सा पुलकसंवृता तस्तु श्रीचिरं तव विभो परा कोमलम्बुजं निर्जगलान्तरे पर्यवेष्टयत् गलसमुद्गतं प्राणमारुतं निरुन्धति वातिहर्हुला अपगत कापि कामिनी तव मुखाम्बुजान् पूगचर्वितं प्रतिगृह्य तत् वक्रपङ्कजे निदधति गता पूर्णकामिता विकरणो वनी संहिहाय माम् अपगतोऽसिका त्वामिह सृषेत्
इति सरोषया तावदेकया सरसदोचनं वीक्षितो भवान् इति मुदा वल्लवीजनैः समो सममुपागतो यामुने तटे ऋतुकुचारं ऋतुकचाम्बरे कल्पितासने भूषणभासुरे पर्यशोभताः कतिविधा कृपा तेऽपि सर्वतः ऋतदयोदयः दयोदय काचिदाश्रिते कतिचिदीदृशा मादृशेष्वपि एपदि तभितो भवान् वल्लवी जनैः अयि कुमारिका नैव सङ्ख्यतां कठिन कठिनतामयी प्रेम कातरे अयि तु चेतसो वो नुवृत्तये कृतमिदं मयेच्युतिवान् भवान् अयि निशम्यतां जीववल्लभा प्रियतमो जनो नेदृशो मम ततिह रम्यतां रम्ययामिनी स्वनोपरोधामि ज्ञालको विभो इति गिराधिकं मोदमेधुरैः प्रजावधूजनैः साकमारमन् कलितु कौतुको रासकेलने गुरुपुरीपते पाहि मां गदात् इति श्रीमन्नारायणीये गोपीनां भगवत्समाधिगमनवर्णनं नाम अष्टषष्टितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकोनसप्ततितमं दशकं रासक्रीडावर्णनं केशपाशधृतपीचिका विदति सञ्चलन् मकरकुण्डलं हारजालवनमालिका ललितमङ्करा गगनसौरभं पीतचेरधृतकाञ्चि काञ्चितमुदञ्च दंसुमणि रासकेलिपरिभूषितं तव हि रूपमे सकलयामहे तावदेव गुतमण्डने कलित कञ्चुदीपकुचमण्डले गण्डलोलमणिकुण्डले युतिमण्डले परिमण्डले अन्तरा सकलसुन्दरी युगलरमणसञ्चरन् मञ्जुलान्तदनुरासकेलिमयीं कञ्जनाभसम्पादताः सुदेव तव वासमानमिह सकेलिरससौरभ दूरतोऽपि खलु नारदागदितमाकलय्य कुतुकाकुला भूष वेशभूषणविलासपेसलविलासिनी सतसमावृता नाकतो युगपदा गता वियति वेगतो दश सुरमण्डली वेणुनादपुतन् कृततानतानकलकानरागगति जना लोभनीय मृदुपादपातकृततालमेल मनोहरं पाणिसङ्ख्यति सङ्कणितसङ्कणं च मुरस सलम्बित कराम्बुजं सोनिबिम्बचलदम्बरं भजत रासकेलिरसदम्बरम् श्रद्धया विरचिता अनुगान कृततारतार मधुरस्वरे नर्तने ललितांगहार मणिभूषणे ब्रह्मदेव कृतपुष्पवर्षमल विशदाङ्कुलं चिन्मये त्वयि निलीयमानमयि निलीयमानमिव निलीयमानमिव सम्मोहो सवधूकुलं पिन्नसन्नतनुमल्लरी तदनु कापि नाम पशुपाङ्गना कं कन्तमंस मवलम्बिते स्म तव कान्तिभारमकुलेक्षणा काचिदाचलितसङ्कुलानव पटीरत्सार घनसौरभम् वञ्चनेन तव संसुचुम्बभुजमञ्चितोरुकुलकाङ्कुरा कापि गण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलं पुण्यपूरनिधि रन्भवाप तव पूकचर्वितरसामृतम् इन्दिरा विहृतिमन्दिरं वनसुन्दरं विनटना
सुन्दरं हि नटनान्तरी तामव्याप्य दधुरङ्गनाभिमुनन सन्मदोम सन्मदोन्मददसान्तरं कानमीसवि विरतं क्रमेण किल वाद्यमेलनं भारतं सम्मु ब्रह्मसम्मुद रसाकुला सदसि केवलन्न तुतुरङ्गना नाविदन्नपि च चिकां किमपि कुत्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बकं भुवि विलम्बितं किमपरं ब्रुवे उदसीम्नि भवनं विलाप्य विश्रुतिं नवाप्य च ततो विभो कीलिसम्मदित निर्मलं से केलिसम्मदित निर्मलाङ्गं निर्मलाङ्गन निर्मलाङ्गनवघर्मले ससुभगात्मनां मन्मदासः सचेतसां पशुपि योषितं सुकृतचोदितः तावदा कलितमूर्तिराददितमारवीरपरमोत्सवान् केलिभेदपरिलोलिताभिरतिलालिताभिरबलालिभिः सैरमीसननुजारचापयसि न यसि चारुनाम विकृतिं यदा यदाः काननेऽपि च विसारि शीतलशिशोरमारुतमनोहरे शूरसौरभमये विलेसित विलासिनी शतविमोहनम् कामिनीरितिः यामिनीषु खलु कामिनीय कविदेवमान् पूर्णसम्मदरसार्णवं किमपि योगि गम्यमनुभावये ब्रह्मशङ्करमुखानपीह वसुपाङ्गनाशु बहुमानयन् भक्तलोकगमनीयरूकपं कमनीय कृष्ण परिपाहि माम् इति श्रीमन्नारायणीये एकोनसप्ततितमं दश रासक्रीडावन्दनम् एकोनसप्ततितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते श्रीमन्नारायण सप्ततितमं दशकं सुदर्शनशापमोक्षवर्णनं शङ्खचूडवधवर्णनं वृषभासुरवधवर्णनं च इति त्वैरसाकुलं रमितवल्लभे वल्लभाः कथाभिसुरमम्बिकाकमितुरम्बिका कानने समेच्छ भवता समं शिशिंसेव्यदिव्योत्सवं सुखं सुषुपुर ग्रसीध्य ग्रसीद्वच मुखा मुग्रनागस्तदा समुन्मुख मधुर्मुखैरभिः तेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु सदा भवान् समुपगम्य सतं बभौ स च निजां तनुं समुपसाद्य वैज्याधरीं सुदर्शन धरप्रबोधनु सुदर्शनाख्योऽस्म्यहं मुनिं क्वचिदसाभासं ताभिहमां यदुर्वाहसं तत् भवत्पदसमर्पणादमलतां गतोऽस्मीत्यसौ सुवन्निजपदं ययो निजपदं च गोपा मुदा तदा खलु सीरिणा विहरति
स्टार्ट भगिनी. You are on mute. दुष्टिवररिष्टः निष्ठुराकृतिरवस्तु निनादः तिष्ठते स्म भवते वृषरूपे टूपी तस्य रोध जगति धृतिहारी मूर्तिमेष बृहतीं प्रदाननः तद्दिमासु परिपूर्णपशूनां छन्दसां निधि मवाप भवन्तं तुङ्गशृङ्गमुखमास्वभियन्तं संगृह्य रभसाभियन्तं भद्ररूपमभितेजमभद्रं मर्धयन्न मम मदयसुरोलोकम् चित्रमध्य भगवन् वृषघातात् तुष्टिराजने वृषस्थिति सूर्यां व्यर्थते च वृषचेतसि भूयान् मोदयिच्च भिनुतो सुरैस्त्वं मोक्षिराणि परिधावत दूरं वीक्षत मया विमोक्षविभेदी इत्यमत्तः सितैः सह भूपै गेहगस्त्वमववात पुरेशा इति श्रीमन्नारायणीये सुदर्शनशापमोक्षवर्णनं शङ्खचूडावधवर्णनं शभासुरवधवर्णनं च सप्ततितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. एकसप्ततितमं दशकं केशवधवर्णनं व्योमासुरवधवर्णनं च यत्नेषु सर्वेषपि नावकेशी केशीशभोजेषु शितुरिष्टबन्धुः तं सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतोऽपि रुक्षैः नादै समुद्भीत सर्वलोकः भवति लोकावधिकोपवाटीं समर्ज्य पापं पुनरापतत्त्वां तार्ष्याद्भिताङ्घ्रेस्तवदाङ्घ्रेशः इच्छे भवक्षो विविनामपादं भृगोपदा घातकथां निशम्य सेनाभिषज्यं दतितीव मोहात् प्रपञ्चयन्नस्य पुराञ्चलन्त्राकु अमुञ्च चिक्षेपित दूरं समूर्चितोऽपि स्यति मूर्छितेन हृदोष्मणा खादितु मातृतस्त्वां वाहदण्डे कृतदिश्च वाह दण्डं यदा मुखे तदानीं तद्वृद्धिरुद्धसनो गतासुः सस्ती भवन्नप्ययमैक्यतमाघात् आलम्बमात्रेण पशोऽसुराणां प्रसादकेनोत्र इवा स्वमेधे कृते त्वया हर्षवसः सुरेन्द्राः स्वां तुष्टुः केशव वनामधेयं कंसायते सौरिसुतस्वमुक्त्वा तं तत्त्वबोधोक्तं
दोत्कं प्रतिरुन्ध्य वाचा प्राप्तेन शिक्षे केशिक्षपणावसाने श्रीनारदेन त्रमभिष्टुतो भूः कदापि गोपैः सह काननान्ते नीलायन क्रीडनलोलुपं त्वां मयात्मजं प्राप दुरन्तमायः वोमा व्योमाभिदो व्योमचरोपविरोधी अचोरपालायितवल्लभेषु चोरायितो गोपपि शिशून्वशूंच्छा को हासु कृत्वा पिदथे शिलाभिः त्वया च बुद्ध्या परिमुद्धितो भूः एवं विधैच्छाद्भुतकेलिभेदैः आनन्दमोच्चामतुलां रजस्य पदे पदे नूतन यन्न सीमां परात्मरूपिन् पवनेशपाया इति श्रीमन्नारायणीये केशववधवर्णनं व्योमासुरवधवर्णनञ्च एकसप्ततितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते कंसो अद्धा द्विसप्ततितमं दशकम् अक्रूरस्य गोकुलयात्रावर्णनं कंसोदनारदगिरावजनासिनं त्वाम् आकर्णदीर्णहृदयः सविगान्धिनेयम् आहूय कार्मुक चलतो भवन्तम् आसेतुमेनमिह नो दहनाधरसायिन् अक्रूर एष भवदङ्गिरपराचिराय तदर्शनाक्ष मनाक्षितपालभीत्या तस्याज्ञयैव पुनरीक्षितुं मुद्यतस्त्वाम् आनन्दभारमतिभूरितरं बभार सोऽयं ददेन सुकृती भवतो निवासं गच्छन् मनोरथगणां त्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पदेन किञ्चिदपि व्यजानात् दक्ष्यामि वेदस्य सगीतगतिं पुंसां पृच्छामि कंसिदपि नाम परिष्वजेयं किं वक्षते सकलो मां कनुवीक्षत स्यात् तत्तं निनाय न भवन्मयमेव मार्गं भूयं क्रमादपि विशन् भवदङ्घ्रीभूतं वृन्दावनं हरिविरञ्च सुराभिवन्द्यः आनन्दमग्न इव लग्न इव प्रमोहे नित्यं दशान्तरमवापन पङ्कजाक्षा पश्यन्न वन्दत भवद्विकृतिस्थिलानि त्वं वंशाश्रेष्ठत भवच्चरणाङ्कितेषु किं ब्रूमहे च बहुजनां हि तदापि जाताम् एवं तु भक्तरतला वितला परात्मन् सायं स गोपभवनानि भवच्चरित्र को गीतामृतकर्णरसायनानि पश्यन् प्रमोदसरिदेव किलोह्यमानः गच्छन् वनसन्नि यन्मयासीत् तावद्ददर्श वसुदोह विलोकलोलं प्रतिपालयन्तं भूमन् भवन्तमयमग्रजवन्तमन्तरन् ब्राह्मणानुजा भूति रससिन्धु विभूत्वमन्तं सायन्तना प्लव विशेष विभक्त गात्रो द्वौ पीतनीलैरुचिराम्बरन् लोभनीयौ रानात्यं प्रपञ्च धृतभूषणचारुवैषौ मन्दस्मितार्धवदनो सयुवायन्ददर्शा दूराद्रतात् समवरुह्य समन्तमेनम् उत्थाप्य भक्तुलकुलमौलि मधोपगूहन् वर्षान्विता कर्षगिरा कुशलानुयोगी प्राणिन्दुह्य सबलोदगृहं निनेदा नन्देन साकममिता धरमर्चयित्वा
तं यादवं ददुदितां निशमय्य दाताम् गोपेषु भूपतिनिदेश कदां निवेद्या नाना कदाभिरहतेन निशामनैषिः चन्द्रागृहे किमुत चन्द्रमका भगागृहेनु राधागृहेनु भवने किमुनेत्र मैत्रविन्दे धूतो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशमरुषरनाथपायाः इति श्रीमन्नारायणीये अक्रूरस्य गोकुला यात्रावर्णनं नाम सप्ततितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते श्रीमन्नारायणे त्रिसप्ततितमं दशकं निशमय्य धावदयानवार्तां वृषमार्ता पशुपालबालिकास्ताः किमिदं कदन्वतीमाः समवेताः परिदेवितान्यकुर्वन् करुणानिधिरेश नन्दसूनुः कथमस्मन् विसृजे धनन्यनाथाः बत नः किमु दैवमेवमासीत् इति तस्त्वद्गतमानसा विलेपुः चरम हरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च परितापभरन्नितम्बिनीनां समयिश्चन्यमुचः सकायमेकम् अचिरादुपयामि सन्निधं वः भवता साधुमयैव सङ्गमश्री अमितां बुनिधौ निमज्ञयसि धृतिमित्याशितता वधूरपार्षीः सविषादभरं सयोज्ञमुच्चैः अतिदूरं वनिता वीक्षमाणः मृदु सिद्धसितातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः मनसा बहुलेन वल्लभानां मनसा चानुगतोदवल्लभानां वनमार्दमृगं विषन्नपुच्छं समतीतो तटीमयासीः नियमाय निमज्जवारिणि त्वाम् अभिवीक्षादधरेऽपि गान्धिनेयं विवशो जनिकिं निदं विभोस्ते ननु चित्रं तव लोकनं समन्तात् पुनरेष निमज्ज पुण्यशाली पुरुषं त्वं परमं भुजङ्गभोगे हरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौघ परिरीतमालुलोके सुरसिद्धौघपरीतमालुलोके सतधा परमात्मसौख्यसिन्धो विनिमग्नं प्रणुवन्त प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धो अनुवृत्त्या पुलकावृतो ययो त्वां किमु शीतलिमाञ्जले यत् पुलको साविति चोदितेन तेन अतिहर्षनिरुद्धरेण सार्धं तदवासी पुनः पवनेश पाहि मां त्वम् इति श्रीमन्नारायणीये भगवतो मधुरा प्रस्थानवर्णनं नाम सप्तसप्ततितमं दशकं समाप्तं त्रिशततमं दशकं समाप्तं नारायण किल गुरो भगवन्नमस्ते नारायण किल गुरो भगवन्नमस्ते।